इदानीम् अग्रिमः कार्यक्रमः। किं वक्रे देहे आत्मा भी वक्रा भवति? क्या टेढ़े मेढ़े शरीर में आत्मा भी टेढ़ा होता है? ये प्रश्न था महामती अष्टावक्र का। महामती अष्टावक्र कौन है? हमारे प्राचीन जो ऋषिकुल, जो ऋषि संप्रदाय है, अस्माकं ये सम्मर्षिणः ऋषयः आसन्, वसिष्ठादयः, विश्वामित्रादयः, तेषु अन्यतमः अपरः कश्चित् अष्टावक्रः। अष्टावक्रस्य प्राधान्येन तस्य परिचितिः अष्टावक्र संहिता इति ग्रन्थे तस्य अनुशासनं विद्यते। अष्टावक्र संहिता इति प्रसिद्धतमः ग्रन्थः, वेरी फेमस बुक। अष्टावक्रस्य जीवने काचित् घटना संजाता आसीत् कैशोरे, इन हिज बॉयहुड एक्चुअली। अष्टावक्रस्य पिता स जनकराजसभायां कश्चित् पंडितः आसीत् वन्दी। वन्दिना सह अष्टावक्रस्य पितुः विवादः संजातः शास्त्रार्थ। तस्मिन् दिने विवाद सभाः भवन्ति स्म। उन दिनों में विवाद सभा होते थे। विवाद सभा क्या था? कोई एक विषय को शास्त्रीय रीति से प्रतिष्ठापित करना है, उसके लिए युक्तियों के ऊपर युक्तियों से जो है परस्पर एक दूसरे को क्रॉस करते हैं, प्रश्न करते हैं। तत्र प्रश्नाः भवन्ति। परंतु तत्र अष्टावक्रस्य पिता पराजितः अभवत्। परंतु बंदिनः अयं समयः आसीत्। समयः मीन्स प्रतिज्ञा। यह पराजयं प्राप्स्यति तस्य समीपे, बंदिनः समीपे, बंदी के पास जो पराजित हो जाएगा शास्त्रार्थ में, उनको जल समाधि लेना पड़ेगा। सह जल समाधिं स्वीकरिष्यति। जल समाधि नाम, जल समाधि मतलब पानी में डूब के उस पंडित को मरना पड़ेगा जो बंदी के पास पराजित हो जाएगा। अतः यतो हि अष्टावक्रस्य पितुः पराजयः अभवत्, सः प्रयातः। ततः अष्टावक्रः कैशोरेव पितृशोकम् आपनोत् इति। परंतु अष्टावक्रः स्वयं कैशोरे ज्ञानी संजातः। शास्त्रम् अधीतवन्तः, आत्मस्थि चकार च। इदानीम् अष्टावक्रः तत्र अष्टावक्रेणापि काचित् प्रतिज्ञा विहिता। बन्दिना सह शास्त्रार्थं विवादं कृत्वा बंदीं पराजेष्यति इति, बंदी को हरा देंगे। जनक राजसभा में पहुंचे अष्टावक्र। उसके बाद क्या हुआ था वो यहाँ पे आप लोग नाट्य रूप में देखेंगे। इदानीमत्र काचित् शास्त्रार्थ सभा भविष्यति। जो प्राचीन दिनों में हम लोग गुरुकुल में देखते थे कि कोई दो पंडित है, दो परस्पर किसी एक चीज को लेके विवादमान है। जैसे कोई बोल रहे हैं ईश्वर एक है, कोई बोल रहे हैं नहीं ईश्वर दो है। तो यहाँ वैसा ही कोई शास्त्रार्थ सभा सभी छात्रों के लिए, सभी अतिथि वर्ग जो आए हैं उन सब के लिए आयोजित किया जाएगा। अभिनय करेंगे हमारे ही छात्रगण। आप लोग देखिए। भवन्तः सर्वे पश्यन्तु। नाट्य रूपम संभाषण रूपम अस्ति। भवन्तः पश्यन्तु, ह्लादं च अनुभवन्तु। नमो नमः। हेलो। हे ब्राह्मण पुत्र, वीणानुमत्या कथमन्तः? वयं शास्त्रार्थाय आचार्य वंदिनम अन्विष्यामहे। भवन्तो बालकौ मानुविष्यतां तं वंदिनम्। अधुना भवन्तो कश्चिदन्याचार्याश्रमं गत्वा शास्त्रं शिक्षिताम्। द्वारपाल एकोपि अग्निस्फुलिंग सुविशाल काननं दग्धुं पर्याप्तः। न च केशस्य श्वेतकर्णे कोऽपि ज्ञानी भवितुं समर्थः। न च कोऽपि धनेन आयुना कुलीनेन महात्मा भवति।
ज्ञान साधको ही ज्ञान वृद्ध महात्मा च भविता अहम तु ज्ञान वृद्ध तस्मात् मह्यम अंतः प्रवेशस्य आज्ञां प्रददातु अन्यथा राज्ञः जनकम आचार्य वंदिनम च मम आगमनस्य वार्तां ज्ञापयतु। द्वारपालक तस्मै अन्तः प्रेषय। हे ब्राह्मण बालक कथम त्वं सभां पश्यन् हसति? महाराज अहं तु एतत् विचिन्त्य भवत्सभायाम् आगतो अस्मि यत् एतेषु विद्वत्सु अहम् आचार्यवन्दिना शास्त्रार्थं करिष्यामि, किन्तु अत्र आगत्य मया अनुभूतं यत् सभायां मूर्खाणां। राजन् मया मम हास्यकारणं तु उक्तम्, अधुना भवान् भवतः मूर्खविदुषां तु पृच्छतु कस्मिन् हसन्ति ते, मयि अथवा तस्मिन् भगवती यः मामित्थम् असृजत्। क्षम्यतां ब्राह्मण कुमार, मह्यं मम सभा अस्मात् अज्ञानात् क्षम्यतां, किन्तु मम निवेदनमिदं यत् भवान् आचार्यवन्दिना शास्त्रार्थाय अधुना परिपक्व न सञ्जातः। आचार्यवन्दिना शास्त्रार्थे पराजयं प्राप्तवतः जलसमाधि अनिवार्या भवति, अतः भवन्तः इतोपि शास्त्राध्ययनं कुर्वन्तु। राजन् आचार्यवन्दिना शास्त्रार्थाय मम गुरुकृपा पर्याप्तम् अस्ति, अपि च यः खलु अमरः तस्य मरणस्य किं वा भयम्, न च कस्मात् अपि महतः कारणात् प्राणविसर्जनं मरणम् उच्यते, अतः आचार्यवन्दिनं पुरस्तात् मह्यं प्रस्तूयतु। अहमेवाचार्यवन्दी अहं शास्त्रार्थाय सन्नद्धोऽस्मि, परन्तु किं त्वया मम शर्तः अवगतो वा? कथं पुनः पुनः एकेन वाचा अस्मभ्यं भायति? यदि भवन्तौ इच्छतः तर्हि द्वौ अपि साकलेन शास्त्रार्थं कर्तुं शक्नुतः। अहं तु एकः एव भवता शास्त्रार्थं करिष्यामि। कः प्रपञ्चः? यत् किमपि दृश्यते तत् सर्वं प्रपञ्चः। यत् दृश्यते दृश्यमानस्य किं तात्पर्यम्? यत् दृष्टिगोचरः मनसः इन्द्रियस्य च विषयः, यच्च अहं स्वं जानामि तदेव दृश्यः इति। यः च द्रष्टा तस्मै कः विजानाति, स्वात्मानं च कः पश्यति? तदात्मानं दर्शनाय न कस्यापि सहायतायाः प्रयोजनं भवति। यथा सूर्यप्रकाशाय दीप प्रयोजनं न भवति, यतोहि सः स्वयं एव प्रकाशमान वर्तते। संसारोऽयं कथं कस्मात् च आयाति? इयं सृष्टि तस्मादेव जाता। कः सः? तत् ब्रह्म सः ईश्वरः, सः एव स्वमायया संसारमिदं सृजति, सः एव रचयिता पालकः संहारकः जगतः। कथं सः परमात्मा संसारमिदं रचयति पालयति संहरति च? यथा उर्णाभिः सृजते गृह्णते च, यथा पृथ्वीव्यामोषधयः सम्भवन्ति, यथा सतः पुरुषात् के श्लोमानि तथा सम्भवति विश्वमिदं। कः जीवः? जीवः आत्मा एव, सः स्वयं एव निर्विकारः, परन्तु अविद्या कारणात् सः आत्मानं शरीरं मानसं च भावयति, यस्मात् सः संसारमिदम् अनुभवति। का विद्या? अनात्मानाम् आत्मा इति, निर्विकारं विकारी इति, अनित्यं संसार च नित्यमिति विवेकः अविद्या। तर्हि का विद्या? आत्मज्ञानम् एव विद्या। सा विद्या या विमुक्तये, या च सर्वविध बन्धनात् अज्ञानात् विमोचयति, सा विद्या। या च द्वैत बुद्धिं निवर्तयति, सा विद्या। विद्या अज्ञानं निवर्तयति, येन मनुष्यः स्वात्मानं विजानाति। साधो साधो। केन मार्गेण ब्रह्म अवगम्यते? द्विविध प्रकारेण तत् अवगम्यते।
आद्यः तावत् यत्किं तत् वस्तु यत् न ब्रह्म यच्च ब्रह्म भिन्नं तस्य निषेधः नाम रूपं विकारं सर्वं विहाय निर्विकारस्य तस्य परमात्मनः ज्ञानमिति। द्वितीयं तावत् सत्यं यथा वर्तते तथैव तस्य विवेकः तत् अस्तित्वस्वरूपं येन विना नास्ति संसारस्य संसारत्वमिति तत् ब्रह्म एव आसीत् ब्रह्म एव अस्ति तस्मात् अहं ब्रह्मास्मि त्वमपि ब्रह्मासि अर्थात् तत्त्वमसि अतः वयं सर्वेपि ब्रह्म एव तस्मात् सर्वं खलु इदं ब्रह्म एव। ब्रह्म कथं ज्ञायते? तच्च यथा यथं सामाजिक व्यवहारेण आध्यात्मिक चिन्तनेन श्रवणेन नित्य अनुभवानां विचारेण मननेन तथा समाधौ तत्ते ज्ञायते। किं तस्य ब्रह्मज्ञानिनः लक्षणं? यः कथयति ब्रह्म जानामि तर्हि अवश्यमेव सः न तत् विजानाति। ब्रह्मज्ञानेन साकम् एव तत् ज्ञानकारणम् अहङ्कारः विनश्यति। किं तत् तर्केण ज्ञायते? न, किन्तु तर्कः सहायकः भवितुम् अर्हति। किं तत् भक्त्या प्रार्थनया च अवगम्यते? न, किन्तु भक्तिः प्रार्थना च सहायके। किं तत् योगेन मननेन च ज्ञायते? न, किन्तु योगः मननं चापि सहायके। शास्त्रार्थस्य तु अन्तः एव न भवति। बहुकालात् परम् आगतः सः कालः यत्र बन्दी निरुत्तरः मौनः जातः। आचार्य उच्चताम उच्चताम आचार्य उच्चताम। जयतु अष्टावक्र जयतु अष्टावक्र। अहं पराजितः अस्मि सन्नद्धोऽस्मि जलसमाधये। न हम आगतः अत्र तुभ्यं जलसमाधिं प्रदानाय। सर्वेपि विचारयन्तु आचार्यवन्दिना अभिमान कारणात् नैकानां निर्दोष विदुषां प्राणः निर्गतः। स्मर्यते आचार्य तेषु निर्दोष विद्वत्सु आसीत् एकः आचार्य काहोडः। अहं तस्यैव पुत्रः। अद्य अहं विजयी भवान् च मया एव पराजितः। यदि अहम् इच्छामि भवते जलसमाधिं प्रयच्छामि किन्तु अहमेवं न करिष्यामि। क्षमा हि एव मम प्रतिशोधः। अहं तुभ्यं क्षमा करोमि। न स्वीकृत्य मम प्राणान् ततोपि अधिकः दण्ड प्राप्तोऽहम्। अवश्यं पश्चाताप रूपाग्निना दहनेन तव हृदयं पवित्रं भविष्यति। तो लाया